पुष्पिते पल्लविते वायुप्रवाहेन गन्धयुक्तेन वातावरणेन साकं ऋतोः अनुकूल सौम्य स्पर्शेन सह उपस्थितास्मि संस्कृत साप्ताहिकीति कार्यक्रमे निधिः तिवारी सर्वेभ्यः श्रोतृजनेभ्यः नैजं नमनं समर्पयामि। श्रोतारः, अद्यत्वे समये वातावरणं शीतलतां प्राप्नोति। अस्मान् परितः नवीनानि पुष्पाणि उद्वेलितानि गन्धप्रसारितानि च सन्ति। तावत् कार्यक्रमस्य प्रवाहः अपि सुभाषितानुभागेन साकं कुर्मः वयम्, यद्धि प्रस्तूयते निधिना। सत्यस्य वचनं श्रेयः सत्यादपि हितं वदेत् यद्भूतहितमत्यन्तम् एतत् सत्यमतं मम। अस्तु तावत् श्रोतारः, साम्प्रतं कार्यक्रमस्य प्रसारणे प्रसंगानुभागः अपि अपेक्षते। यथा वातावरणे सकल पञ्चतत्त्वानि अपेक्षितानि, तथैव कार्यक्रमे एतस्मिन्नपि अनेके अनुभागाः अपेक्षन्ते। तावत् एतस्मिन् क्रमे प्रसंगानुभागं श्रूयन्तां नरेन्द्र दत्त सेमवालेन साकम्। प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरम् पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्दस्मितम् मृगमदोज्ज्वलभालदेशम्। प्रियाः बान्धवाः, यथा समस्ते जगति कारणं विना कार्यं नैव सम्भवति, तथैव अस्मिन् कार्यक्रमेऽपि नैकेषां प्रभागानाम् अन्तर्गतं साप्ताहिकी वार्तायाः पृष्ठे कारणमस्ति। कारणम् इदमस्ति यत् समस्ते जगति घटितानां घटनानां विषये ज्ञानसंवर्धनमिति। सुष्ठु तावत् सुषमा कुमारी प्रस्तौति कार्यकारणभावैः लसिताः भरिताश्च साप्ताहिकी वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना पुणे नगरे विकसित त्रीणि परमरुद्र सुपर संगणक यन्त्राणि राष्ट्राय समर्पितानि। जम्मूकश्मीरे विधानसभीय निर्वाचनानां द्वितीय चरणे 57.03% मतदानम् आकलितम्। भारतदेशेन अन्ताराष्ट्रिय निर्णय प्रक्रिया विशिष्टरूपेण संयुक्त राष्ट्र सुरक्षा परिषदः संरचनायां सद्यः परिष्कारस्य आवश्यकतायां बलं प्रदत्तम्। इस्राएल देशस्य सैन्य प्रमुखेण लेबनान देशे सम्भावित आक्रमणान् आलक्ष्य सञ्चेतनं निर्दिष्टम्। मुम्बय्यां भीषणवृष्टेः जनजीवनं दुष्प्रभावितं सञ्जातम्। ऋतुविभागेन महाराष्ट्रस्य बहुषु क्षेत्रेषु गुजरात, सिक्किम, पश्चिम बंगालस्य हिमालयीय क्षेत्रे भीषणातिभीषणवृष्टेः संभावना प्रकाशिता। प्रियमित्राणि, चराचर संसारे ये जीवाः प्रगतिशीलाः वर्तन्ते तेषां पार्श्वे प्रयोजनमस्ति। प्रयोजनं विना मन्दोऽपि नैव प्रवर्तते। तथैव प्रयोजनस्य निहितकरणार्थं गुरुजनानाम् उपस्थितिः अस्माकं जीवने महत्वपूर्णा अस्ति। ज्ञानविज्ञानक्रमे एतस्मिन् पुनीत त्रिपाठिना साकं विद्यते विद्वान् एषः। आयान्तु उभयोर्मध्ये जातः संवादः श्रूयते अस्माभिः। प्रियाः श्रोतारः, ज्ञानविज्ञानक्रमे अस्मिन् संवादाय मया सह अधुना आकाशवाण्याम् उपविष्टाः सन्ति जम्मूकश्मीर प्रान्तस्य कटरायां स्थितस्य श्री माता वैष्णोदेवी गुरुकुलस्य प्रधानाचार्याः अपि च पंडित प्रताप नारायण मिश्र युव साहित्यकार सम्मानेन सम्मानिताः डॉक्टर धनञ्जय मिश्र आचार्याः। आकाशवाणी पक्षतः भवतां सुस्वागतम् अस्ति अत्र। नमस्काराः महोदय। नमस्कारः
महोदय, मम प्रथमः प्रश्नः अयमस्ति यत् जम्मूकश्मीरराज्ये संस्कृतपरम्पराणां विकासाय गुरुकुलीय व्यवस्थानां योगदानं भवता कथं दृश्यते? महोदय, जम्मूकश्मीर राज्यं प्राक्तनं संस्कृतवैभवस्य सदनं वर्तते। उच्यते यद् प्राचीनकाले काश्मीरे एव विदुषां वैदुष्यपरीक्षणं भवति स्म। तत्रत्याः बिल्हण कल्हणादि बहवो संस्कृतविद्वांसः महाकवयः सम्पूर्णेऽपि जगति सुप्रसिद्धाः आसन्। मध्ये पारतन्त्र्यकाले प्रायः अत्र संस्कृतभाषायाः संस्कृतज्ञानां च दुःस्थितिः जाता, किन्तु साम्प्रतिके काले पुनः संस्कृतस्य स्थितिः सुदृढा जायमाना अस्ति। तत्र आधुनिकानि गुरुकुलानि महत्वपूर्णं योगदानं ददतः सन्ति। तत्र मुख्यं कारणमस्ति गुरुकुलेषु कल्पिता वर्तमान व्यवस्था। एताभिः व्यवस्थाभिः सन्तुष्टाः जनाः संस्कृतं पाठयितुं पुत्रान् गुरुकुलं प्रेषयन्ति। छात्राः आधुनिकविषयैः सह संस्कृतं पठित्वा स्वकीय परम्परां विस्तारयन्तः सन्ति। अत्र विशेषरूपेण उल्लेखनीयः वर्तते श्री माता वैष्णोदेवी श्राइन बोर्ड इत्यनया संस्थया सञ्चाल्यमानं श्री माता वैष्णोदेवी गुरुकुलम्, यत्र साम्प्रतं प्रायः 200 छात्राः संस्कृतशास्त्राणां परम्परानुसारम् अध्ययनं कुर्वन्तः सन्ति। तथा अत्र सर्वेषां छात्राणां भोजन, आवास, वस्त्र, शिक्षण शुल्कादीनां सर्वमपि निःशुल्कं वर्तते। महोदय, मया ज्ञातं यत् भवता बहूनां संस्कृतनाटकानां निर्देशनमपि कृतमस्ति। तस्मिन् पक्षे किमपि प्रकाशम् आक्षिपन्तु। आम्, सत्यं। मया मालती माधवम्, कौमुदी मित्रानन्द प्रकरणम्, मृगाङ्कलेखा, बालरामायणम् इत्यादि नाटकानां निर्देशनं कृतमस्ति। एतेषां नाटकानां निर्देशनं मया केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः आयोजितेषु संस्कृत नाट्य महोत्सवस्य विविधानां प्रतियोगितानां कृते कृतम्। आधुनिक चलचित्रवत् प्रसिद्ध गायकेभ्यः गीतानां, संस्कृत गीतानाम् एतेषु नाटकेषु समायोजनं विशिष्टमासीत्। मञ्चे प्रदर्शितानि तानि नाटकानि दर्शकैः बहुधा प्रशंसितानि। ओहो महोदय, सम्प्रति समाजे एषः प्रश्नः बहुवारम् आयाति यत् संस्कृतेन आजीविकायाः अवसराः सन्ति न वा? युव संस्कृत प्रतिनिधिरूपेण अत्र भवतां किं मन्तव्यम् उत वा चिन्तनं? कृपया प्रतिपादयन्तु। प्रश्नोऽयं साम्प्रतं बहु उपयोगी वर्तते। संस्कृतक्षेत्रे आजीविकायै बहवः अवसराः सन्ति। तद्यथा शिक्षा क्षेत्रे, सेनायां, प्रशासनस्तरे, क्रीडाक्षेत्रे, राजनीतौ, शोधक्षेत्रे, विश्वविद्यालयेषु, महाविद्यालयेषु, विद्यालयैश्च शिक्षणावसराः इत्यादयः। एवं योग्यछात्राणां कृते बहवः आजीविकावसराः उपलभ्यन्ते। तत्र मुख्यतया फलित ज्योतिषं, योगकर्म, पाण्डित्यकर्म अपि बहवः सन्ति। ओहो महोदय, मया ज्ञातं यत् भवान् स्वकविः तथा भवता स्वकविता संग्रहाय युव पुरस्कारः अपि प्राप्तोऽस्ति। अतः तस्य कविता संग्रहस्य विषये किमपि विषयोपस्थापनं करोतु। आम्, तस्य कविता संग्रहस्य नाम कुम्भवती इत्यस्ति। वस्तुतः तस्मिन् संग्रहे श्रीकृष्ण भक्ति समाश्रितम् एकं गीतं वर्तते, कुम्भवती रे शृणु कमलानि इति। अतः तदाधारेण तस्य कविता संग्रहस्य नाम तथा मया कृतमस्ति। प्रायः 50 पृष्ठात्मके पुस्तकेऽस्मिन् 25 कवितानां, संस्कृतगीतानां संग्रहो वर्तते। महोदय, अस्माकं श्रोतृजनेभ्यः रिपीट महोदयः अस्माकं श्रोतृजनेभ्यः स्वीयाः कवितायाः किमपि अंशं श्रावयतु। तस्मात् कविता संग्रहात् एकं शृङ्गारगीतं श्रावयामि। विधाय वेणीं नवाङ्गने त्वं, विधाय वेणीं नवाङ्गने त्वं माभ्रमनगरान्तम्, विधाय वेणीं नवाङ्गने त्वं माभ्रमनगरान्तम्, समुद्घाटयति धीरः कश्चिद् स्वान्तः वृत्तान्तम्, समुद्घाटयति धीरः कश्चिद् स्वान्तः वृत्तान्तम्,
विधाय वेणीम् नवाङ्गने त्वम् आभ्रमनगरान्तम् समुद्घाटयति धीरः कश्चिद् स्वान्तः वृत्तान्तम् नेत्रे कमले मुखम् तु चन्द्रः बिन्दुः चन्द्रांशुः नेत्रे कमले मुखम् तु चन्द्रः बिन्दुः चन्द्रांशुः अधरे रागो ममानुरागः सोऽयं न्यासांशुः नेत्रे कमले मुखम् तु चन्द्रः बिन्दुः चन्द्रांशुः अधरे रागो ममानुरागः सोऽयं न्यासांशुः छिद्यन्ते तव लावण्येन प्रेमि हृदयानि संलापेषु किन्नु करोषि मुग्धे हसितानि विधाय वेणीम् नवाङ्गने त्वम् माभ्रमनगरान्तम् समुद्घाटयति धीरः कश्चिद् स्वान्तः वृत्तान्तम् समुद्घाटयति धीरः कश्चिद् स्वान्तः वृत्तान्तम् धृत्वा नव नव परिधानम् यद् गच्छसि राजपथम् धृत्वा नव नव परिधानम् यद् गच्छसि राजपथम् प्रत्यापणमागच्छसि नूनम् यूनाम् नेत्रपथम् धृत्वा नव नव परिधानम् यद् गच्छसि राजपथम् प्रत्यापणमागच्छसि नूनम् यूनाम् नेत्रपथम् बीजम् वपसेऽनुरागरूपम् कुरु तद्रसान्वितम् बीजम् वपसेऽनुरागरूपम् कुरु तद्रसान्वितम् पोष्य रसैश्च प्रीतिवल्लरीम् वर्धय प्रेमवनम् विधाय वेणीम् नवाङ्गने त्वम् माभ्रमनगरान्तम् समुद्घाटयति धीरः कश्चिद् स्वान्तः वृत्तान्तम् समुद्घाटयति धीरः कश्चिद् स्वान्तः वृत्तान्तम् स्वानन्दाय भवेत्तव हासः कस्य न रोगाय स्वानन्दाय भवेत्तव हासः कस्य न रोगाय रुष्टिः तुष्टिः त्वत्परिपुष्टिर्मत्संवेगाय स्वानन्दाय भवेत्तव हासः कस्य न रोगाय रुष्टिः तुष्टिः त्वत्परिपुष्टिः मत्संवेगाय धृत्वा शाटिकाञ्चलम् मावह प्रच्छन्नम् धृत्वा शाटिकाञ्चलम् मावह प्रच्छन्नम् गृहीतवसनायैते तन्वी न स्यात् कार्यान्तम् गृहीतवसनायैते तन्वी न स्यात् करणीयम् विधाय वेणीम् नवाङ्गने त्वम् माभ्रमनगरान्तम् समुद्घाटयति धीरः कश्चिद् स्वान्तः वृत्तान्तम् समुद्घाटयति धीरः कश्चिद् स्वान्तः वृत्तान्तम्। मधुरम् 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 साधु। महोदयः, भवता साक्षात्काराय स्वीय बहुमूल्य समयः प्रदत्तः। एतदर्थम् आकाशवाणी पक्षतः अहम् पुनीत त्रिपाठी भवते धन्यतावचांसि समर्पयामि। अहमपि आकाशवाणी दलाय सर्वेभ्यः धन्यवादाः। मे सुहृद श्रोतारः, समग्रेऽपि विश्वे नानाविधकार्यक्रमाः समेषां मनसि उत्साहम् उद्वेलयति। संस्कृतभाषा जगत्यपि नैके कार्यक्रमाः आयोज्यन्ते ये संस्कृतानुरागिणां मनसि भाषां प्रति स्नेहं प्रकटयन्ति। एनं स्नेहं समादाय उपस्थितास्ति ऋचा झा। दिल्ली प्रदेशस्य संस्कृत संस्कृति विकास संस्थानस्य दिल्ली विश्वविद्यालयस्य दक्षिण परिसरस्य संस्कृत विभागस्य श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य च संयुक्त तत्त्वावधाने अस्य वर्षस्य अन्ताराष्ट्रिय संस्कृत विदुषी सम्मेलनं
श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य स्वर्ण जयन्ती सभागारे अस्य मासस्य 25 दिनाङ्के आयोजितम्। सम्मेलनमिदं प्रातः 9:30 प्रारब्धम् तथा च इदं प्रत्यक्षाभासीय माध्यमयोः जातम्। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयेन भारतीय ज्ञान व्यवस्थायाः आलोके जनसञ्चार संस्कृत पत्रकारिता च इत्येतस्मिन् विषये 2 दिवसीया राष्ट्रिय संगोष्ठी समायोजिता। अस्याः उद्घाटनम् अस्य मासस्य 24 दिनाङ्के सञ्जातम्। नवदिल्लीस्थस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य सहयोगेन नवदिल्ल्याः संस्कृत संवादस्य, दिल्ली विश्वविद्यालयस्य राजधानी महाविद्यालयस्य संस्कृत विभागस्य च संयुक्त तत्त्वावधाने 2 दिवसीया संगोष्ठी समायोजयिष्यते। सम्मेलनमिदं राजधानी महाविद्यालये आगामी मासस्य 5-6 दिनाङ्कयोः भविष्यति। अस्यां शोधार्थिनः शोधपत्रमपि प्रेषितुं शक्नुवन्ति। शोधार्थिनः शोधपत्रं सितम्बर मासस्य 30 दिनाङ्कं यावत् प्रेषितुं शक्नुवन्ति इति। बालाः संस्कृत भाषायाः उन्नत्यै प्रगत्यै च बालानां सरलतायै सरलायां संस्कृत भाषायाम् एकं कवितापाठनं करोति रिङ्कू जोशी। अवनितलं पुनरवतीर्णा स्यात् संस्कृत गङ्गाधारा, धीर भगीरथ वंशोऽस्माकं, धीर भगीरथ वंशोऽस्माकं, वयं तु कृतनिर्धाराः, वयं तु कृतनिर्धाराः। निपततु पण्डित हर शिरसि, प्रवहतु नित्यमिदं वचसि, प्रविशतु वैयाकरणमुखं, पुनरपि वहता जनमनसि। पुत्रसहस्रं समुद्धृतं स्यात्, यान्तु च जन्म विकाराः, धीर भगीरथ वंशोऽस्माकं, धीर भगीरथ वंशोऽस्माकं, वयं तु कृतनिर्धाराः। ग्रामं ग्रामं गच्छाम, संस्कृत शिक्षां यच्छाम, सर्वेषामपि तृप्तिहितार्थं, स्वक्लेशं नहि गणयेम। कृते प्रयत्ने किं न लभेत, एवं सन्ति विचाराः, धीर भगीरथ वंशोऽस्माकं, धीर भगीरथ वंशोऽस्माकं, वयं तु कृतनिर्धाराः, वयं तु कृतनिर्धाराः। या माता संस्कृतिमूला, यस्या व्याप्तिः सुविशाला, वाङ्मयरूपा सा भवतु, लसतु चिरं सा वाङ्माला। सुरवाणीं जनवाणीं कर्तुं यतामहि कृतिशूराः, धीर भगीरथ वंशोऽस्माकं, धीर भगीरथ वंशोऽस्माकं, वयं तु कृतनिर्धाराः, वयं तु कृतनिर्धाराः। श्रोतारः, अन्तिमः प्रभागः अधुना समायातः एक भारत श्रेष्ठ भारत इत्याख्यः कृष्णप्रसाद उपाध्यायः समुपस्थापयति एनं प्रभागम्। तावत् मिलित्वा शृणुमः वयम्। प्रियाः बान्धवः, आगच्छन्तु भवन्तः एक भारत श्रेष्ठ भारतेति उपक्रमे विभिन्नानां भाषाणाम् एकैकं वाक्यं श्रोतुम्। अहं भारतभक्तोऽस्मि। वन्दे मातरम् संस्कृतम्। मैं भारत भक्त हूँ। वंदे मातरम हिंदी। मैं भारत भक्त हूँ। वंदे मातरम नेपाली। मैं एजन देश प्रेमिक। वंदे मातरम असमिया। संस्कृत समुपासकाः बान्धवाः, कार्यक्रमस्यास्य अयम् अङ्कः साम्प्रतम् अवसीयते। नवीनाङ्कम् अवलम्ब्य अग्रिमे सप्ताहे वयम् पुनरेकवारम् उपस्थिताः भविष्यामः। तावत्पर्यन्तम् भवन्तः सर्वे nsdssanskrit@gmail.com इत्यत्र कार्यक्रमसम्बद्ध स्वीय प्रतिक्रियाः प्रेषयन्तु। एतदर्थं वयं प्रतीक्षारताः भवामः। श्रोतारः, तावत्पर्यन्तम् पुनर्मिलामः। नमो नमः।